नमः सखीनां पुरोगानां चक्षुषे नमो दिवे नमः पृथिव्यै सप्रथसभां मे गोपाय एतसभ्याः सभासदः तानिन्द्रियावतः कुरु सर्वमायुरुपासताम् सर्वेभ्यः श्रीमहाभागवतजनेभ्यो नमः सर्वेभ्यः श्रीवैष्णवेभ्यो नमः। ओम श्रीमत्पद्मासनस्थं शशिमधवलं शान्तमानन्दकन्दं वामाङ्गारूढलक्ष्मी वरकुचयुगलन्यस्तहस्तप्रशस्तम् ऊर्ध्वे सङ्घं च चक्रं दधतभजहरं दक्षिणे संयहस्तं वन्दे लक्ष्मी नृसिंहं प्रचुरमभयदं भक्तलोकैकवन्द्यम् मानातीतप्रतिविभवां मङ्गलं मङ्गलानां वक्षपीठे मधुविजयनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकमहिमप्रार्थनीनां प्रजानां श्रेयो मूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुमरविन्ददलाजटाक्षं रामं निशाचरविनाशकरं नमामि। मन्दारमूले मदनाभिरामं बिम्बादरे पूरितवेणुनादं गोगोपगोपीजनमध्यसंस्थं गोपं भजे गोकुलपूर्णचन्द्रं वसुदेवसुतं देवं कंसचानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं वन्दे श्रीनयनोत्पलस्य शिशिनं शेषाचलाधीश्वरं ब्रह्माद्यर्चितपादपद्मयुगलं लोकैकनेत्रोत्सवम् वासिष्ठैः सनकादिभिर्मुनिगणैः संसेव्यमानं सदा भक्तानामखिलार्थदायिनमहं श्रीवेङ्कटेशं गुरुम्। ॐ गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हदन्तं रूप्यन्तं तापयन्तं दिवि भुवि तितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं घूर्णयन्तं सरनिकरसतैः लक्ष्मीनारसिंहं नमामि। ॐ अयं मुहूर्तस्तु मुहूर्तोऽस्तु मुहूर्तकाले सूर्यादीनां ग्रहाणामत्यन्त आनुकूल्यता फलसिद्धिरस्तु। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि। यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीरुद्रो भूधर्हि ध्रुवानीकर्मकर्ममां स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजं नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम्। येषां हृदिस्थो भगवान् मङ्गलादतनं हरिः लाभस्तेषां जगस्तेषां कुतस्तेषां पराभवः। येषामिन्दीवरस्यामो त्रयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। यस्यग्रदवक्त्राद्याः पारिषद्याः परस्सतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। स्रौतस्मार्तादिकं कर्म निखिलं येन सूत्रतं तस्मै समस्तवेदार्थ विजयविखनसे नमः।
శ్రీలక్ష్మీనారాయణాభ్యాం నమః ఉమామహేశ్వరాభ్యాం నమః వాణీ హిరణ్యగర్భాభ్యాం నమః సకే పురందరాభ్యాం నమః శ్రీమతే విఘనసే నమః భృగుమరేచ్చత్రికశ్చభేభ్యో నమః. అందరూ కూడా నేను చెప్పేది పలకండి. భగవతః భగవతః కర్మణ భగవత భగవత అనుగృహీతో అనుగృహీతో భగవత అనుధ్యాతో భగవత్ ధ్యాత్వా భగవత్ కర్మ కరిష్యామి కరిష్యామి తత్ తత్ భగవాన్ భగవాన్ అనుమన్యతాం. అనుమన్యతాం. ఓమవక్రామంత భూతాని పిశాచాః ప్రేత